अस्य श्री शनैश्वर स्तोत्र मंत्रस्य दशरथ ऋषिः शनैश्वरो देवता त्रिष्टुप छन्दः शनैश्वर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोथ बभ्रुः कृष्णः शनिः पिंगलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषा गणेन्द्रा गंधर्व विद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माषगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणातिमन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वतीं पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मः तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्त्वदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः सौहरते पिनाकी एकस्त्रिधा रुग्यजुसाममूर्तिः तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः पठति प्रभाते नित्यं सुपुत्रैः पशुबान्धवेश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोणस्थः पिंगलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्वरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्वरकृता पीडा न कदाचित् भविष्यति। इति श्रीदशरथ प्रोक्तं श्रीशनैश्वरस्तोत्रं सम्पूर्णम्। अल्ट्रा डिवोशनल के सारे अपडेट्स पाने के लिए बेल आइकन दबाइए।